विश्ववेदाः सुखिनस्तारिक्षो सुखिनो बृहस्पति दधातु पयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रदिशः सन्तु मह्यं विष्णोरराटमसि विष्णोः सत्येतो विष्णोः श्रीरविष्णो ध्रुवो श्री वैष्णवमसि विष्णवे त्वाग्निर्देवता भातु देवता चन्द्रमा देवता बसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वमा भवोद्भवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्पिकरणाय नमो बलिविकरणाय नमो बलाय नमो बलप्रसनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तुरूपेभ्यः महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोत्पत्तिः ब्रह्मा शिवो मे अस्तु सदा शिवो मां शिवो नामा शिवधितिष्ठे पिता नमस्ते यस्व मामाहि पुंसीः निवर्तयाम्यायुषे नाध्याय प्रजनन् सुप्रजा स्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासु वा जद्भद्रं तन्न आसु वा द्यौः पृच्छगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वे खाम वा एकवेदानागुरसो यस्साम सर्वे खामे वैनमेतद्वेदानागुरसेन विकिञ्चति ओम शान्तिः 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 सुशान्तिर्भवतु सर्वारिशान्तिर्भवतु अनेन श्री रुद्राभिषेक करुणा श्री भवानी शंकर महारुद्रा प्रियता न मम सदाशिवार्पणमस्तु।